ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु चातुरर्थिकप्रकरणं पठन्तः स्मः। अस्य चातुरर्थिकप्रकरणस्य अस्माकं क्रमे तत्र पञ्चमः पाठः गतपाठः प्रवृत्तः। तस्मिन् पञ्चमे पाठे अस्माभिः तत्र सर्वादौ सूत्रं पठितं तदशिष्यं संज्ञा प्रमाणत्वात् इति। तत्र तस्य अर्थः दृष्टः, नाम युक्तवद्वचनं न कर्तव्यं। कुतः? संज्ञानां प्रमाणत्वात्, अर्थात् युक्तवद्भावः यः वर्तते यश्च लुपियुक्तवद्व्यक्तिवचने इत्यनेन सूत्रेण उच्यते सः अशिष्यः, अर्थात् शासितुं न शक्यः। कुतः? संज्ञानां प्रमाणत्वात्, नाम संज्ञाशब्दाः एते ये वर्तन्ते, कुरवः, अङ्गाः, वङ्गाः, कलिङ्गाः, पञ्चालाः इत्यादयः वा, तेषां तत्र लिङ्गवचनादिकं सर्वं लोकादेव सिद्धं भवति इति। लौकिकव्यवहारादेव तत्सर्वम् अस्माभिः ग्राह्यं भवति। अतः तदर्थं पार्थक्येन अनुशासनं न कर्तुं शक्यते। कियद्वा तत्र अनुशासनं कर्तव्यम्, अथवा अनुशासनं तत्र इदमित्थं तया एव वक्तुं कष्टं भवति इति उक्तं। नाम युक्तवद्भावः यः प्राचीनैः उक्तः, नाम पाणिनेः अपि प्राक्तनैः वैयाकरणैः उक्तः, तस्य युक्तवद्भावस्य प्रकृते खण्डनं क्रियते सूत्रकारेण, अर्थात् प्रत्याख्यानं क्रियते। तत्र तेन विविधाः युक्तयः प्रदर्श्यमानाः वर्तन्ते। तासु युक्तिषु एव अग्रिमः क्रमः तेन, नाम अग्रिमं सूत्रं तेन पठितं यत् लुब्योगाप्रख्यानात् इति। नाम लुबपि तत्र न कर्तव्यः। यदि युक्तवद्व्यक्तिभावः न कर्तव्यः, सः लोकसिद्धः यदि, तर्हि लुपि सति एव खलु युक्तवद्भावः उच्यमानः अस्ति भवद्भिः, तर्हि सः तु लोकादेव युक्तवद्भावः सिद्धः इति मया उच्यते। अतः तत्र यदि युक्तवद्भावः न कर्तव्यः तर्हि लुपि सति युक्तवद्भावः भवति इति यदुच्यते, तदर्थं लुपपि न कर्तव्यः। लुपः अपि अपेक्षा तत्र नास्ति। अतः जनपदे लुप् इत्यादिभिः यः लुप् उच्यमानः वर्तते सः अपि न कर्तव्यः। कुतः? लौकिकव्यवहारादेव सर्वस्मिन्नपि तत्र प्रपञ्चे सिद्धे। अतः एवं खलु, तस्य एव विषयस्य अग्रे दृढीकरणं कुर्वन् उक्तवान् अग्रिमेण सूत्रेण, योगप्रमाणे च तदभावे दर्शनं स्यात् इति। योगप्रमाणे, अर्थात् तत्र योगः नाम सम्बन्धः इति खलु। योगप्रमाणे सति तदभावे, अर्थात् सम्बन्धस्य यत्र अभावः वर्तते, सम्बन्धपरिमापकाः ये तत्र भवन्ति जनाः, तस्य निवासः, अदूरभवश्च इत्यादि विषये तेषां, नाम तद अभावे, तस्मिन् अभावे सति अपि, नाम तेषाम् अभावे सति तु प्रत्ययस्य लुगेव स्यात्। तत्र च अस्माभिः गतपाठे विवरणेन ज्ञातं, पञ्चालाः इत्याख्याः क्षत्रियाः यस्मिन् देशे वर्तन्ते सः देशः अथवा सः जनपदः पञ्चालाः इति भवति इत्युच्यते। एवं खलु। तर्हि यदि सम्प्रति तत्र पञ्चालाः न वर्तन्ते परन्तु शूद्राः वर्तन्ते, शूद्राणामेव तत्र नाम राज्यं वर्तते अधुना, तथापि नाम शूद्राणां राज्यं वर्तते, तर्हि सः जनपदः पञ्चालाः इत्येव खलु व्यवह्रियते।
अथवा तस्य नामान्तरं परिवर्तितं भवति वा इति तु नास्ति खलु। तर्हि अधुना येषां सम्बन्धकारणेन तस्य जनपदस्य नाम पञ्चालाः इति जातम् आसीत्, ते एव यदि न तत्र सन्ति तर्हि पञ्चालशब्दात् विहितः यः प्रत्ययः अस्ति तस्य अपि तत्र लोपः एव स्यात्, परन्तु सः लोपः तु न दृश्यते। पञ्चालाः इति प्रयोगः तु दृश्यते एव, एवं खलु। तर्हि योगेन एव नाम अस्माकं सूत्रैः तत्र अभाव नाम योगप्रमाणे सति तदभावे नाम तत्र सम्बन्धिनः ये वर्तन्ते तेषाम् अभावे सत्यपि तत्र तस्य जनपदस्य नाम पञ्चालाः वङ्गाः अङ्गाः कलिङ्गाः इत्यादि श्रूयते खलु। तत्र अङ्गाः न सन्ति चेदपि अङ्गाः इति तस्य व्यवहारः इत्येव भवति। वङ्गाः न सन्ति तत्र तदापि तस्य जनपदस्य नाम वङ्गाः इत्येव भवति। तर्हि तत्र सम्बन्धाभावे चातुरर्थिकस्य चातुरर्थिकः प्रत्ययः अपि तत्र न स्यात्, परन्तु प्रत्ययश्रवणं भवति। कथं तत् प्रत्ययश्रवणं तर्हि भवति इति यदि अहं पृच्छामि भवतां कृते, तर्हि भवन्तः किं वदेयुः इति चेत् लोकादेव तत्सर्वं ग्राह्यं संज्ञाप्रमाणत्वात् इत्येव खलु वक्तव्यं। तर्हि कुतः पञ्चालानाम् तत्र अभावे सत्यपि पञ्चालाः नाम शूद्रादीनामेव तत्र इदानीम् उपस्थितिः वर्तते। पञ्चालाख्याः क्षत्रियाः न सन्ति, तथापि तस्य जनपदस्य नाम पञ्चालाः इत्येव वर्तते। तथापि तत्र सः व्यवहारः यः क्रियमाणः वर्तते सः लोकसिद्धः, लोकेनैव सः व्यवहारः अस्माभिः गृहीतो भवति। अतः एतादृशानां शब्दानाम् अनुशासनं कर्तुं न शक्यते। अशिष्यं शासितुम् अयोग्यं न शक्यते, शासितुम् अशक्यम् इति। तत्र व्याख्यात्रापि निर्दर्शनं दत्तमासीत् यत् पञ्चालाङ्गवङ्गादिशब्देषु योगस्य अर्थात् अवयवार्थस्य प्रमापकत्वे सति तदभावे अर्थात् तेषां नाम अवयवार्थस्य अभावे सति अर्थात् पञ्चालादयः यदा तत्र न भवन्ति तदेव कथयति तदभावे अर्थात् पञ्चालाङ्गादिक्षत्रियसम्बन्धाभावे सम्प्रति शूद्रादिराजके जनपदे पञ्चालादिशब्दो न प्रयुज्येत यदि तथा वयम् अत्र प्रत्ययविधानं कुर्वन्तः आगच्छामः। चातुरर्थिके एते प्रत्ययाः भवन्ति, अतः एते पञ्चालाः यदि उच्येत इति भवन्ति इति यदि कथयामः तर्हि पञ्चालादिशब्दस्य प्रयोगः एव तत्र न स्यात्, परन्तु प्रयुज्यते। तदेव व्याख्याता कथयति प्रयुज्यते च यतः तत् प्रयोगस्तु भवत्येव। अतः पञ्चालादिशब्दाः जनपदविशेषेषु केवलरूढाः इत्येव युक्तं, नाम ते केवलरूढाः। यथा लोके रूढ्याः श्रूयमाणाः वर्तन्ते तद्वदेव अत्रापि ग्राह्याः। तेषाम् अनुशासनं कर्तुं प्रकृतिप्रत्ययविभागं प्रदर्शयितुम् अपेक्षा नास्ति। तद् यथावत् लोकात् ग्राह्यं तदशिष्यं संज्ञाप्रमाणत्वात्, नाम लोकादेव तेषां ग्रहणं कर्तव्यम् इति। एवं खलु। ततः एतावान् विषयः अस्माभिः गतपाठे पठितः आसीत्। एवञ्च अयं पञ्चमः पाठः गतपाठः चातुरर्थिकप्रकरणस्य आसीत्। इदानीं षष्ठः पाठः अस्य तद्धितेषु विद्यमानस्य चातुरर्थिकप्रकरणस्य आरब्धः भवति। तत्र अस्माभिः कौमुदीकारेण योगप्रमाणे च तदभावे दर्शनं स्यात् इत्यस्य यः अर्थः उक्तः तमर्थं वयं पठामः। तत्र व्याख्याता कथयति तदाह यदि हि योगस्य इति मूले उक्तं यदि हि योगस्य अवयवार्थस्य इदं बोधकं स्यात् तदा तदभावेन दृश्येत इति। पश्यन्तु इदानीं गतपाठे अस्मिन् पाठे च कृतं विवरणम्, अस्य सूत्रस्य यद् विवरणम् अस्माभिः कृतं व्याख्यात्रा च या अवतरणिका उपनिबद्धा सा अस्माभिः ध्यानेन श्रुता यदि, तर्हि अत्र यः अर्थः उच्यमानः वर्तते ग्रन्थकारेण तस्य अर्थस्य अवगमनाय क्लेशः एव न भविष्यति।
एवं खलु। अतः तदेव तत्र उक्तं यदि हि योगस्य अवयवार्थस्य योगस्य अर्थात् अवयवार्थस्य नाम सम्बन्धविशेषस्य यथा पञ्चालाः इत्याख्याः क्षत्रियाः सन्ति अस्मिन् देशे अतः अयं देशः अथवा जनपदः पञ्चालाः इत्युच्यते। अवयवार्थस्य इदं बोधकं स्यात् खलु। अयं जनपदः भवति अतः भवति कुतः यतः अत्र पञ्चालाः वसन्ति यदि स्यात् तर्हि तदभावे न दृश्येत। तर्हि तदभावे तर्हि ते तत्र न सन्ति इदानीं पञ्चालाः क्षत्रियाः। चिन्तयन्तु शूद्रादयः तत्र क्षत्रियभिन्नाः तत्र अन्ये वर्तन्ते। तर्हि तदभावे तु सः प्रत्ययः एव तत्र न तिष्ठेत्। यतः अर्थविशेषे सः प्रत्ययः बहुभिः कृतः वर्तते। चतुर्थी तत्र गृहीता भवति अस्माभिः, परन्तु सा चतुर्थी तत्र न गम्यते। तर्हि सः प्रत्ययः अपि तत्र न स्यात्। प्रत्ययः यदि तत्र नास्ति तर्हि कथं वा पञ्चालाः इत्यादयः प्रयोगाः सिद्ध्येयुः, सिद्ध्यन्ति च श्रूयन्ते च। अतः एव एषा सर्वापि व्यवस्था लोकादेव ज्ञेया। तत्र पञ्चालानाम् अभावे सत्यपि शूद्राणां भावे चापि शूद्राणां सत्त्वे चापि तत्र पञ्चालाः इत्यादयः यः प्रयोगाः श्रूयन्ते ते रूढाः लोके व्यवह्रियन्ते। अतः यथा लोके व्यवह्रियन्ते तद्वदेव स्वीकर्तव्याः। तत्र विशेषेण प्रकृतिप्रत्ययविभागस्य अपेक्षा नास्ति। अतः प्रत्ययोपि येषां विषये न विधेयः। प्रत्ययः एव नास्ति तर्हि लुबपि न कर्तव्यः। लुब् यदि नास्ति तर्हि लुपि सति युक्तवद्भावस्यापि वक्तव्यस्य प्रयोजनं नास्ति इति आचार्यः पाणिनिः अत्र कथयन् अस्ति। समीचीनम् इति एतावान् विशेषः योगप्रमाणे च तदाभावे दर्शनं स्यात् इति सूत्रगतः। समीचीनम्। इदानीम् अग्रे कथयति, अग्रिमसूत्रस्य अवतरणिकायां कथयति। किं कथयति? अथ प्रसङ्गात् अन्यदपि पूर्वाचार्ये परिभाषितं निराचष्टे इति। नाम प्रसङ्गवशात् पूर्वाचार्यैः अन्यदपि किमपि विधानम् उक्तं तस्यापि प्रत्याख्यानं करोति। निराचष्टे तस्यापि तदेव निराख्या नाम तदेव निःशेषेण आख्या तस्य प्रत्याख्यानविशेषः एव प्रायः। अस्तु, सूत्रं पठित्वा ज्ञास्यते। अग्रिमं सूत्रं तत्र भवति प्रधानप्रत्ययार्थवचनमर्थस्यान्यप्रमाणत्वात् इति। तत्र सूत्रस्य पदच्छेदम् आदौ द्रक्ष्यामः। सूत्रे प्रथमं पदं भवति प्रधानप्रत्ययार्थवचनं। प्रथमाविभक्तेः एकवचनं तत्पदं भवति। द्वितीयं पदं भवति अर्थस्य। तृतीयं पदं भवति अर्थस्य इत्यत्र षष्ठीविभक्तिः अस्ति, वयं जानीमः। तृतीयं पदं भवति अन्यप्रमाणत्वात् इति। अन्यप्रमाणत्वात् इति पञ्चमी विभक्तेः एकवचनं भवति। सम्यक्। तत्र समासः द्रष्टव्यः। समस्तपदानां विग्रहपूर्वकं समासविचारः कर्तव्यः। प्रधानञ्च प्रत्ययश्च प्रधानप्रत्ययौ, एवं खलु। इतरेतरयोगद्वन्द्वः। अर्थस्य वचनम् अर्थवचनम्, एवं किल। षष्ठी तत्पुरुषः। प्रधानप्रत्यययोः अर्थवचनं प्रधानप्रत्ययार्थवचनम् आहत्य षष्ठी तत्पुरुषः अस्मिन् पदे वर्तते। सम्यक्। पुनः उच्यते प्रधानं च प्रत्ययश्च प्रधानप्रत्यययौ इतरेतरयोगद्वन्द्वः। अर्थस्य वचनम् अर्थवचनं। तर्हि प्रधानप्रत्ययौ इति एकं पदं साधितम्, अर्थवचनम् इति एकं पदं साधितम्। इदानीम् अनयोः समासः भवति पुनः प्रधानप्रत्यययोः अर्थवचनं प्रधानप्रत्ययार्थवचनम्। एवञ्च
षष्ठीतत्पुरुषः अत्र वर्तते। एवं किल प्रधानप्रत्ययार्थवचनम् अर्थस्य अन्यप्रमाणत्वात्। इदानीम् अन्यप्रमाणत्वात् एतस्यापि विग्रहं पश्यामः। अन्यस्य प्रमाणम् अन्यप्रमाणं षष्ठीतत्पुरुषः। अन्यप्रमाणस्य भावः अन्यप्रमाणत्वं त्वप्रत्ययः अत्र भवति। तस्मात् अन्यप्रमाणत्वात् इति प्रकृतसूत्रं प्रति अपि तदशिष्यं संज्ञाप्रमाणत्वात् इत्यस्मात् सूत्रात् तदशिष्यम् इति अनुवर्तते। समीचीनम् इति अस्य विग्रहः अनुवृत्तिविचारश्च। व्याख्याता किं कथयति तत् पश्यामः। तत्र मूले सूत्रार्थं पश्यामः। प्रत्ययार्थः प्रधानम् इत्येवं रूपं वचनम् अपि अशिष्यम् इति। कुतः? अर्थस्य लोकतः एव सिद्धेः इति। यथा तत्र पाणिनेः प्राक्तनाः आचार्याः केचन इत्थं प्रतिपादयन्ति। किं तन्नाम? प्रधानोपसर्जने प्रधानार्थं सः ब्रूतः, प्रकृतिप्रत्ययौ सहार्थं ब्रूतः इति। नाम प्रधानः यत्र कश्चन भवति, उपसर्जनः च यत्र भवति। प्रधानः नाम मुख्यः, उपसर्जनः नाम गौणः। तौ उभावपि मिलित्वैव तत्र प्रधानार्थं ब्रूतः, नाम प्रधानस्य अर्थस्य कथनं कुरुतः इति कथयन्ति प्राक्तनाः आचार्याः। अपि च प्रकृतिप्रत्ययौ सहार्थं ब्रूतः, नाम प्रकृतिः अपि च प्रत्ययः, अनयोः मेलनेन तत्र सहार्थस्य अपेक्षा भवति। नाम अपेक्षितस्य अर्थस्य प्रकटनं भवति। यदा प्रकृतिप्रत्ययाभ्यां तत्र सन्नियोगेन अथवा प्रकृतिप्रत्ययोः तत्र साहित्ये सति, अर्थात् उभयोः मेलने सत्येव कस्यचित् एकस्य अर्थस्य प्रतीतिः जायते इति यदुच्यते तदपि वस्तुतः न, तदपि लोकादेव सिद्धं। यथा अत्र एकं निदर्शनं ददामि, ततः परं व्याख्यातारमपि पश्यामः, पुनः मूलं प्रति च आगच्छामः। तत्र प्रथमवृत्तिकारः सरलं निर्देशनं ददाति। किं नाम? यथा तत्र राजपुरुषमानय, तत्र यः राजा भवति, यः पुरुषः भवति, उभयोः मध्ये उभयोः अपि आनयनं तु न भवति खलु। एवं किल? तर्हि तत्र राजपुरुषमानय इति लोके यदा प्रयुज्यते तदा ते, अथवा यः आनेता भवति, आनयति यः, सः राजविशिष्टं पुरुषम् आनयति। अर्थात् राज्ञः यः सेवकः कश्चन पुरुषत्वेन तत्र स्थितः, अथवा कश्चन पुरुषः राज्ञः सेवकत्वेन स्थितः, तम् आनयन्ति। राजपुरुषम् आनय इति यदि कथयामः तदा समीचीनं। तर्हि अयं व्यवहारः तु लोकादेव सिद्धः भवत्येव खलु। अतः प्रधानोपसर्जने प्रधानार्थं सः ब्रूतः, नाम यत्र प्रधानः अपि च उपसर्जनः अर्थात् गौणः यदा मिलितः भवति क्वचित्, तर्हि तत्र प्रधानस्य एव अर्थस्य ग्रहणं कर्तव्यं, गौणस्य अर्थः न कर्तव्यः। प्रधानस्य एव अर्थस्य ग्रहणं कर्तव्यं, गौणः यः वर्तते तस्य अर्थस्य ग्रहणं न कर्तव्यम् इति। एतादृशान् नियमान् वक्तुमपि नियमः न कर्तव्यः इति पाणिनिः आचार्यः कथयति। कुतः? तल्लोकादेव सिद्धम्। राजपुरुषः इत्यत्र समासविधानं कर्तव्यं, तत्सत्यं, तस्य अनुशासनं सर्वं कर्तव्यं, परन्तु प्रधानः अपि च उपसर्जनः यः वर्तते तौ मिलित्वैव कस्यचित् प्रधानस्य अर्थं कथयतः इत्येतदर्थं कश्चन नियमः कर्तव्यः इति अपेक्षा नास्ति। कुतः? यथा लोके यः अयं प्रधानः अस्ति, अयं गौणः अस्ति इति सर्वं न जानाति, सः अपि राजपुरुषमानय इति श्रुते सति राजविशिष्टः पुरुषः, नाम राज्ञः यः पुरुषः अस्ति तस्य पुरुषस्य एव आनयनं खलु करोति।
वा न वा? अथवा राज्ञः आनयनं करोति? न। अथवा यः राज्ञः पुरुषः नास्ति, अन्यः कश्चन सामान्यः पुरुषः अस्ति, तस्य आनयनं करोति इति तु न भवति। अर्थात् अयं प्रधानः, अयं गौणः इत्यादि शास्त्रीयपरिभाषाविवेकं विना अपि लोके अयं व्यवहारः सर्वोपि दृश्यते। अतः ततः सः अयं व्यवहारः यथावत् स्वीकर्तव्यः, ग्राह्यः। तस्य तद् शासितुम् अयोग्यम् अथवा न शक्यं, शासितुम् अशक्यं, तदपि लोकादेव ग्राह्यम् इति। एवं किल। अपि च केचन प्रकृतिप्रत्ययौ सहार्थं ब्रूतः इति अपि केचन कथयन्ति। यथा औपगवम् आनय इति कथयामः तर्हि तत्र उपगुशब्दात् अणप्रत्ययः कृतः भवति। नाम उपगोः यः अपत्यम् औपगवः तम् आनय इति कथयामः। तर्हि प्रकृते अपि प्रकृतिप्रत्ययविभागं प्रदर्शयित्वा अत्र प्रदर्श्य, नाम प्रकृतिप्रत्ययविभागः अन्वाख्यानं सर्वं कर्तव्यं, परन्तु प्रकृतेः अर्थः प्रधानः अस्ति अथवा प्रत्ययस्य अर्थः प्रधानः अस्ति अथवा प्रत्ययस्य गौणः वा प्रकृतेः प्रधानो वा इति एतादृशं वक्तुमपि अपेक्षा नास्ति। कुतः? लोकादेव तत्सिद्धिः जायते खलु। लोके यः उपगुशब्दात् अणप्रत्ययं विधाय तत्र तस्यापत्यम् इत्यस्मिन् अर्थे अणप्रत्ययः वर्तते, अतः औपगवः इत्यस्य अर्थः भवति तस्य पुत्रः, उपगुः भवति औपगवस्य, उपगुः इत्यस्य अर्थः भवति औपगवस्य पिता। तर्हि एवं प्रकृतिप्रत्ययपूर्वकम् अर्थविवेचनं विना अपि लोके औपगमम् आनय इत्युक्ते सति उपगुः न आनयः, तस्य पुत्रः आनयः इति अर्थबोधः जायते एव खलु। अतः तत्रापि प्रकृत्यर्थः प्रधानो वा गौणो वा अथवा प्रत्ययार्थः प्रधानः वा गौणः वा इति एतादृशं वक्तुमपि अनुशासनं न कर्तव्यं। तत् शासितुम् अयोग्यं। कुतः? लोकादेव सिद्धत्वात् इति। अतः मूलसूत्रं पश्यन्तु भवन्तः। किं? प्रत्ययार्थवचनम्, अर्थात् राजपुरुषः इत्यादिषु कः प्रधानः अस्ति, कः अप्रधानः वर्तते, अपि च प्रत्ययार्थवचनं नाम अस्य प्रत्ययस्य कः अर्थः वर्तते, एषः प्रकृत्यर्थं पोषयति वा अथवा पृथक्तया भिन्नः अस्य कश्चन अर्थः वर्तते, एतादृशम् अर्थवचनम् अपि अशिष्यं, तद् गतसूत्रात् तदशिष्यम् इत्यस्य अनुवृत्तिः आनेय, नाम शासितुम् अयोग्यम् अथवा शासितुम् अशक्यम् इति। कुतः? अन्यप्रमाणत्वात्। अत्र अन्यशब्दः लोकवाचकः भवति। नाम लोके एव तस्य लौकिकव्यवहारादेव निर्वाहत्वात्, नाम लोके एव तस्य लौकिकः व्यवहारः एव तत्र प्रमाणभूतः भवति। अतः लौकिकं व्यवहारं दृष्ट्वैव तत्र अस्माभिः इत्थं निर्णेतव्यं भवति। तदर्थं पृथक्तया शास्त्रं कर्तव्यम् इति नास्ति। तदेव अत्र मूले उक्तं। किं? प्रत्ययार्थः प्रधानम् इत्येवं रूपं वचनम् अपि अशिष्यम्। नाम प्रत्ययस्य अर्थः प्रधानः वा प्रकृतेः अर्थः प्रधानः वा इति एतादृशम् अपि अशिष्यं, नाम शासितुम् अयोग्यं। कुतः? अर्थस्य लोकतः एव सिद्धेः, नाम यः अर्थः वर्तते, प्रत्ययस्य यः अर्थः वर्तते, तस्य लोकतः एव सिद्धिः जायते इति दीक्षितमहोदयस्य अत्र अभिप्रायः। नाम तस्य सः सूत्रस्य अर्थम् एवम् अत्र उक्तवान्। अयमर्थः कथमागतः? तदर्थं किञ्चित् सूत्रे विद्यमानानि यानि मूलपदानि सन्ति तेषाम् अपि अर्थविवेचने अस्माभिः बुद्धिः कर्तव्या भवति। एतदेव पुरस्कृत्य व्याख्याता कथितवान्। पश्यन्तु। प्रकृत्यर्थं प्रति प्रत्ययार्थः प्रधानं विशेष्यं। प्रकृतिः भवति, तस्याः कश्चन अर्थः भवति, प्रत्ययः भवति, तस्य कश्चन अर्थः भवति। अतः प्रकृत्यर्थं प्रति प्रत्ययार्थः प्रधानम्, अर्थात् विशेष्यं। प्रकृत्यर्थस्तु तद्विशेषणम् इत्येवं यत्पूर्वाचार्यवचनं तदपि इत्यर्थः। तद्वचनम् अपि न तत्र किं गृह्यते? अर्थात् अशिष्यम्, अर्थात् शासितुम् अयोग्यम् इति उच्यते तत्र। नाम अत्र अस्य तदेव व्याख्यातुः अभिप्रायः स एव। नाम अत्र अस्य प्रत्ययार्थस्य प्राधान्यं वर्तते अथवा अत्र प्रकृत्यर्थस्य एव प्राधान्यं वर्तते इति एतत् सर्वं प्राधान्यं वक्तुमपि पृथक्तया
शासनम् अर्थात् अनुशासनम् अर्थात् शास्त्रलक्षणं किमपि कर्तव्यमिति नापेक्षितम्। कुतः? अन्यप्रमाणत्वात्, लोकप्रमाणत्वात् इत्यर्थः। अन्यशब्देन लोकः गृहीतः इत्युक्तमेव। समीचीनम् इति सूत्राणामेव अत्र तदेव प्रत्याख्यानपक्षः एव जायमानः वर्तते। जनपदे लुप् तद् लुपियुक्तवद्व्यक्तिवचने इत्यतः युक्तवद्भावः यः आरब्धः तद् युक्तवद्भावादारभ्य एतावत् पर्यन्तम्। अतः इमानि वचनानि सर्वाणि न क्रियन्ते चेदपि चिन्ता नास्ति, लोकादेव सर्वमिदं सिद्धं भवति इति मध्ये आगत्य प्रथमाध्यायस्थः विषयः सम्बन्धवशात् तत्र दीक्षितेन उच्यमानः वर्तते। सूत्रद्वयम् इतोपि वदन्नस्ति, तस्य प्रकरणस्य एव तत्रत्यमेव, अतः तदपि द्रक्ष्यामः। अग्रे कानिचन वार्तिकानि अपि वक्ष्यन्ते। सद्यः एतस्मिन् सूत्रे तु एतावानेव विशेषः वर्तते। अग्रे कथयति, सूत्रमस्ति अग्रे किं कालोपसर्जने च तुल्यं, तत्रैव साक्षात् अग्रिममेव सूत्रं भवति। कस्मात्? प्रधानप्रत्ययार्थित्यादिसूत्रात् अनन्तरमेव कालोपसर्जने च तुल्यम् इति सूत्रं भवति। तत्र पदच्छेदः कालोपसर्जने इति प्रथमाविभक्तेः बहुवचनान्तं भवति। च इति अव्ययपदं भवति, तुल्यम् इति प्रथमान्तं भवति। समीचीनं। कालश्च उपसर्जनं च कालोपसर्जने इति प्रथमाविभक्तेः द्विवचनमिति उक्तमेव। इतरेतरयोगद्वन्द्वः अत्र भवति। प्रकृतसूत्रं प्रति अपि तदशिष्यं संज्ञाप्रमाणत्वात् इत्यस्मात् सूत्रात् अशिष्यम् इति अनुवर्तते। तत्र अस्य सरलतया अर्थं कथयामि चेत् कालोपसर्जने च तुल्यम् अर्थात् कालः उपसर्जनञ्च अशिष्यम् अर्थात् शासितुम् अशक्यं भवति। नाम कालविधानमपि अपि च उपसर्जनत्वविधानमपि। कुतः इत्येतत् तुल्यहेतुत्वात्। अर्थात् तुल्यहेतुत्वं नाम लोक यथा गतसूत्रे अन्यप्रमाणत्वम् इति उक्तं खलु, तद्वदेव अत्रापि तद् अन्यप्रमाणत्वं तुल्यम् अस्ति। कुतः? लोकप्रमाणत्वात्। तत्र उदाहरिष्यते। व्याख्याता किं कथयति? कालश्च उपसर्जनं चेति समाहारद्वन्द्वात् विषयसप्तमी। अस्तु। अशिष्यत्वम् इति अनुवृत्तं भावप्रधानम् आश्रीयते, एवं खलु? नाम भावप्रधानं तद् अशिष्यम् इति शासितुम् अशक्यम् इति खलु तत्र प्रतिपाद्यते। अतः भावप्रधानं तत्पदम् अत्र आश्रीयते, एवं खलु? भावः नाम धात्वर्थः इति खलु? सः तस्य प्राधान्यं यस्मिन् शब्दे तादृशः अयं शब्दः तत्र अथवा इदं पदं भावप्रधानं पदं भवति इति। अतः तादृशम् अत्र आश्रीयते इति। भावः क्रिया अपि भवति, एवं खलु? अतः क्रियाप्रधानं कस्याः क्रियायाः प्राधान्यं नाम शासनक्रियाया वर्तते, अनुशासनक्रियाया वर्तते, अथवा तदेव तत्र शब्दानां व्युत्पादनक्रिया अथवा शब्दानां अत्र विधानक्रियाया वर्तते, सा अनुशासनक्रिया एतयोः विषये अपि लोकादेव सिद्धा भवति। अथवा तद् अनुशासनविधानं कयोः? कालस्य विषये, उपसर्जनस्य च विषये अपि विधानं लोकादेव कालनिर्णयः अर्थात् इतोपि सरलतया कथयामि, कालनिर्णयः अथवा उपसर्जनत्वनिर्णयोपि लोकादेव प्रशस्तः भवति इति। तयोः अनुशासनाय अपि तत्र यत्नः न कर्तव्यः इति। तद् लोकादेव ग्राह्यम् इति कथयति। तत्र कथयति सूत्रार्थं कथयति। कालविषये उपसर्जनविषये, उपसर्जनत्वं नाम गौणत्वम् इति मया पूर्वमपि उक्तं। कालविषये उपसर्जनविषये च यत्पूर्वाचार्याणां विशेषवचनं तत्रापि अशिष्यत्वं समानम् इत्यर्थः, एवं खलु? तत्रापि अशिष्यत्वं समानरूपेण अस्माभिः बोध्यम् इति। नाम तदपि लोकादेव अन्यप्रमाणत्वादेव सिद्धं भवति, लोकादेव तत् सिद्धं भवति इति।
कथयति तद्विशेषवचनं विशदयन् व्याचष्टे, नाम तस्य विस्तरेण तस्य विशदीकरणं कुर्वन् अर्थात् व्याख्यानं कुर्वन् कथयति। किं कथयति? मूले अतीतायाः इत्यादिना इति मूले पश्यन्तु। कथयति अतीतायाः रात्रेः पश्चात् अतीतायाः रात्रेः पश्चार्धेन एवं रीत्या पदच्छेदः आगामिन्याः पूर्वार्धेन च सहितः दिवसः अद्यतनः। समीचीनम् इति केचन कथयन्ति। विशेषणम् उपसर्जनम् इत्यादि पूर्वाचार्यैः परिभाषितं। तत्रापि अशिष्यत्वं समानं, नाम तदपि लोकादेव ग्राह्यं। कुतः? लोकप्रसिद्धेः इति। नाम तत्र केचन आचार्याः तत्र प्रातः कालादारभ्य, नाम प्रातःकालः नाम सूर्योदयः, ततः आरभ्य रात्रौ 12वादनं यावत् यः कालः वर्तते सः कालः अद्यतनकालः भवति इति कथयन्ति। केचन आचार्यास्तु अतीताया रात्रिः तस्याः 12वादनादारभ्य अग्रिमायाः नाम या रात्रिः आगमिष्यति तस्याः रात्रेः 12वादनं यावत् यावान् कालः अस्ति तम् अद्यतनकालं कथयन्ति। तर्हि अयं भेदः कुतः? लोकादेव। लोके तथा तत्र तथा रीत्या अद्यतनकालस्य विषये मान्यताः वर्तन्ते, ते तथा अङ्गीकुर्वन्ति। एवमेव उपसर्जनविषये अपि अस्ति, एवं खलु? केचन कथयन्ति अप्रधानम् उपसर्जनं, नाम अप्रधानं यद्भवति तद् उपसर्जनं भवति, एवं खलु? अपि च क्वचित् उपसर्जनस्य भिन्नार्थः अपि स्वीकृतः भवति। उपसर्जनस्य अप्रधानम् इत्येव अर्थश्चेदपि तद् अप्रधानमिति उपसर्जनम् अप्रधानं भवति इत्युक्त्वा एव तस्य बोधः जायते इति तु न खलु। तत्तु आदौ अपि लोके अपि आदावेव तत्र तस्य प्रवृत्तिः अस्ति एव। राजपुरुषः इति उच्चार्यते सति पुरुषस्य एव प्रधानस्य अर्थस्य ग्रहणं भवति, अप्रधानस्य राज्ञः ग्रहणं न भवति, एवं किल? अतः तत्र एतत् सर्वमपि यद्विधानं पूर्वाचार्यैः कृतं वर्तते, नाम अयम् अद्यतनकालः, अयम् अनद्यतनकालः, इदम् उपसर्जनम्, इदम् अनुपसर्जनम्, एतस्य शासनं कर्तुमपि अपेक्षा नास्ति, अथवा अस्य अनुशासनम् अर्थात् किमपि विधानं कर्तुमपि अपेक्षा नास्ति। इदमपि अस्माभिः लोकादेव ग्राह्यं। तदेव दीक्षितवर्यः कथयति अतीतायाः रात्रेः पश्चार्धेन आगामिन्याः पूर्वार्धेन च सहितः दिवसः अद्यतनः इति यत् पूर्वाचार्यैः विधानं कृतं वर्तते। अपि च विशेषणम् उपसर्जनं भवति, अर्थात् गौणं भवति इत्यादि पूर्वाचार्यैः परिभाषितं यत् परिभाषितं वर्तते, यद् उक्तं वर्तते, तत्रापि अशिष्यत्वं समानं। नाम यथा पूर्वम् अस्माभिः अशिष्यत्वम् उक्तं, नाम तद् शासितुम् अयोग्यं, शासितुम् अशक्यम् इति। कुतः? लोकप्रसिद्धेः। लोके यथा अर्थः तथैव ग्राह्यः। यथा अद्यतनकालः अयमेव इति लोके सर्वत्र न व्यवह्रियते। अतः अस्माभिः लोकात् एतादृशेषु विषयेषु निर्णयः शास्त्रे अपि कर्तव्यः इति आचार्यस्य अभिप्रायः। व्याख्याता किं कथयति पश्यन्तु। किमपि न कथयति। व्याख्याता सूत्रार्थम् उक्त्वा तत्रैव स्थितं। प्रकृत्यर्थं प्रतिप्रत्यार्थः प्रधानं विशेष्यं, प्रकृत्यर्थस्तु विशेषणञ्चेति इति वक्तव्यं। नैव विशेषणः एव, तद्विशेषणः। प्रकृत्यर्थस्तु तद्विशेषणः नैव, तदपि न युज्यते। विशेषणञ्चेति इत्येव वक्तव्यं। तद्विशेषणञ्चेति, यतः विसर्गलोपोऽपि नास्ति। अतः पाठं किञ्चित् सम्यक् कुर्वन्नस्मि। तद्विशेषणञ्चेति। अस्तु, समाहारद्वन्द्वात् विषयसप्तमी। अस्तु, भवतु। नाम तत्सर्वं पूर्वमपि दृष्टं। तर्हि आहत्य सूत्रस्य अभिप्रायः एषः एव।
अयं प्रधानः अयम् अप्रधानः अत्र प्रकृत्यर्थः प्रधानः अथवा प्रत्ययार्थः प्रधानः इति एतत् सर्वं वक्तुम् अपि पूर्वाचार्यैः यानि लक्षणानि कृतानि वर्तन्ते तेषामपि अपेक्षा नास्ति तत्सर्वमपि लोकादेव निर्वाह्यम् इति अभिप्रायः। समीचीनम् इति एतावान् एव विशेषः अस्मिन् सूत्रे वर्तते। इदानीं लुपियुक्तवद्व्यक्तिवचने इति सूत्रानन्तरम् एकं सूत्रं यद् पूर्वं न पठितवान् अधुना पठन् अस्ति तत् सूत्रमपि कथयति। तत् सूत्रम् एवं वर्तते। कथं? नाम प्रत्याख्यानं सर्वं विधाय इदानीम् अग्रे तत्र नाम तदेव लुपियुक्तवद्व्यक्तिवचने इति एतादृशम् एव विधानं विधायकं सूत्रम् अग्रे कथयन् अस्ति। प्रत्याख्यानविषयः एतावता समाप्ताः एतैः सूत्रैकैः। तदशिष्यं संज्ञाप्रमाणत्वात् लुब्योगाप्रख्यानात् योगप्रमाणे च तदाभावे दर्शनं स्यात् प्रधानप्रत्ययार्थवचनमर्थस्यान्यप्रमाणत्वात् कालोपसर्जने च तुल्यम्। इदानीं पूर्वाचार्याणामेव कश्चन विधानविशेषः अत्र उच्यमानः अस्ति। तत्र सूत्रं विशेषणानाञ्च जातेः इति। तत्र प्रथमं पदं भवति विशेषणानां, षष्ठी तत्र विभक्तिः भवति, बहुवचनं च तत्र अस्ति। ततः परं च इति अव्ययपदं वर्तते। तदनन्तरम् आ इति एकम् अव्ययम् अस्ति तत्र आ। तदनन्तरं जातेः इति पञ्चमी विभक्तेः एकं पदं भवति। आ इति तत्र आङ् अस्ति, तच्च भवन्तः जानन्ति मर्यादाविविध्यादिषु अर्थेषु प्रयुज्यते। तद्विषयकं विधानम् अस्माभिः गतप्रकरणेषु पठितं वर्तते, किञ्चित् कारके किञ्चित् समासे। भवतु। तर्हि प्रकृतसूत्रं प्रति लुपियुक्तवद्व्यक्तिवचने इति सर्वमपि अनुवर्तते। तत्र सूत्रार्थः अधुना ज्ञेयः। तत्र व्याख्याता किं कथयन् अस्ति तत् पश्यामः। कस्य विशेषणानाम् इत्याकाङ्क्षायां विशेषणानाम् इति खलु उक्तम्। तर्हि कस्य विशेषणानाम् इति आकाङ्क्षा उत्तिष्ठत्येव, जिज्ञासा जायते खलु। तत्र उच्यते लुबित्यनुवृत्तं षष्ठ्या विपरिणितं सम्पद्यते लुप्तप्रत्ययार्थस्य इति लभ्यते। तदा लुबर्थस्येति तद्वदिति उपरि पश्यन्तु, सूत्रार्थं पश्यन्तु मूले। लुबर्थस्य विशेषणानाम् अपि तद्वत् लिङ्गवचने स्तः जातिं वर्जयित्वा इति। लुबर्थः यः वर्तते, पञ्चालानां निवासः जनपदः कः? पञ्चालाः इति खलु पठितम् अस्माभिः। तर्हि लुबर्थः अत्र कः वर्तते? जनपदः। सः कः? सः बहुवचने व्यवह्रियमाणः पञ्चालाः इति पदं तत्, अथवा लुबर्थेन अस्य बोधो भवति इत्यर्थः। समीचीनं। तर्हि तत्र सूत्रेण किम् उच्यमानमस्ति तत् सूत्रार्थे अवधानं कुर्वन्तु। लुबर्थस्य विशेषणानाम् अपि, नाम तत्र पञ्चालाः इति यत् लुबर्थ नाम यस्मिन् अर्थे तत्र प्रत्ययः कृतः अस्ति, यस्य लोपः कृतः, तस्य सः लुप् यः कृतः सः कस्मिन् अर्थे कृतः? जनपदार्थे खलु कृतः वर्तते। यतः प्रत्ययः एव जनपदार्थे अस्ति, तर्हि प्रत्ययस्य लुपपि जनपदार्थे एव सम्पन्नः खलु। अतः लुबर्थः कः? पञ्चालाः। तस्य विशेषणं किं वर्तते? उदाहरणे पश्यन्तु, रमणीयाः इति तदुदाहरणे द्रक्ष्यामः। आदौ सूत्रार्थं पुनः पश्यन्तु। लुबर्थस्य विशेषणानामपि तद्वद्लिङ्गवचने स्तः, एवं खलु। नाम
लुबर्थस्य यथा लिङ्गं वचनं च वर्तते तद्वत् तस्य विशेषणस्यापि लिङ्गं वचनं च भवति इति। जातिं वर्जयित्वा, परन्तु जातौ तु तथा न भवति, एवं खलु। तद् प्रत्युदाहरणे स्पष्टीभविष्यति। तद्वत् नाम नैव तद्वत् इति लुबर्थवत् न, प्रकृतिवत्। तच्छब्देन तत्र प्रकृतिः ग्राह्या, तदेव व्याख्याता कथयति। तद्वदिति अर्थात् प्रकृतिवदित्यर्थः, एवं खलु। प्रकृतिवत् लुपि युक्तवद्व्यक्तिवचने, नाम तत्र प्रकृतिवदेव लुबर्थस्यापि व्यक्तिः अपि च लिङ्गं भवति स्म इत्येव खलु, न तु विशेष्यानुसारं भवति स्म। नाम तत्र जनपदः कः, पञ्चालाः इति। तस्य जनपदः इत्येतदनुसारं प्रकृतिः तद् व्यक्तिः लिङ्गं च न भवति स्म, अर्थात् क्षन्तव्यः लिङ्गं वचनं च न भवति स्म। वचनम् अर्थात् संख्या, लिङ्गं संख्या च न भवति स्म। परन्तु यस्याः प्रकृतेः सः प्रत्ययः विहितः जनपदार्थः चतुर्थ्यां जनपदे अर्थे गम्यमाने यः प्रत्ययः विहितः तस्याः प्रकृतेः यल्लिङ्गं यच्च वचनं तदेव तत्र निष्पन्नस्य रूपस्यापि भवति स्म, यथा पञ्चालाः इति। तर्हि अत्र कथयन्नस्ति, नाम लुबर्थस्य यानि विशेषणानि वर्तन्ते, यथा पञ्चालाः लुबर्थः, तेषां विशेषणानामपि प्रकृतिवदेव लिङ्गं वचनं च भवति इति सूत्रस्य अर्थः। विस्तरस्तु इतोपि उदाहरणे कथयिष्यते। तर्हि अग्रे कथयति, लुपियुक्तवद्व्यक्तिवचने इत्यस्मात् उत्तरं पठितम् इदं सूत्रं तत्रैव व्याख्यातुम् उचितम् इति पूर्वमपि उक्तमासीत्। न मया स्मारितं, मया तत्रैव उक्तमासीत्, परन्तु व्याख्यात्रा तु अधुना उच्यमानं वर्तते। नाम अष्टाध्याय्यां लुपि युक्तवद्व्यक्तिवचने इति सूत्रानन्तरम् एतत् सूत्रं पठ्यते। किं, विशेषणानां च जातेः। तर्हि तत्रैव एतस्य व्याख्यानं करोति स्म चेत् यः कोऽपि अपायः, या कापि हानिः न भवति स्म, तत्रापि व्याख्यातुं शक्नोति स्म इति ग्रन्थकारः भट्टोजिदीक्षितः व्याख्यात्रा परामृश्यते। अस्तु, भवतु। नाम अत्र दीक्षितः स्वतन्त्रः भवतु। अग्रे कथयति, उदाह्रियते पञ्चालाः रमणीयाः इति। तत्र उच्यते पञ्चालानां निवासः जनपदः पञ्चालाः इति अस्माभिः पूर्वं साधितं। कथयति, अत्र प्रत्ययार्थजनपदं प्रति विशेषणस्यापि प्रत्ययार्थः कः, जनपदभूतः, यश्च पञ्चालाः इति पदेन बोध्यते सम्यक्, तं प्रति विशेषणस्यापि, विशेषणशब्दः कः, रमणीयशब्दः। उदाहरणे पश्यन्तु, मूले पञ्चालाः रमणीयाः इति खलु उच्यते। अतः जनपदं प्रति विशेषणस्यापि रमणीयशब्दस्य, नाम रमणीयशब्दः यः वर्तते तस्य प्रकृतिवद्बहुवचनम् इति। तर्हि प्रकृतिः जनपद आम् इति, क्षन्तव्यः, पञ्चाल आम् इति आसीत् खलु, तच्च बहुवचने आसीत्। अतः तद्वदेव लुबर्थस्य यद्विशेषणं रमणीयाः इति, तर्हि तस्यापि प्रकृतिवदेव बहुवचनं भविष्यति। तर्हि पञ्चालाः रमणीयाः जनपदः इत्येव वक्तव्यं, पञ्चालाः रमणीयः जनपदः इति न वक्तव्यं। कुतः, विशेषणानां च जातेः इति विशिष्टा काचित् व्यवस्था अत्र अस्ति। एषा व्यवस्थापि तदैव यदा लोके तथा दृश्यमानम् अस्ति। अतः एतादृशम् अन्यदुदाहरणं ददाति, गोदौ रमणीयौ इति। तत्र उच्यते गोदयोः निवासः जनपदः, तस्य निवासः इत्यस्मिन् अर्थे। सः जनपदः कः, गोदौ एवं किल। सः जनपदः गोदः इति न भवितुमर्हति। कुतः, लुपियुक्तवद्व्यक्तिवचने इति नियमात्। समीचीनम्। अतः गोदौ जनपदः इत्येव वक्तव्यं। जनपदः स्यान्नाम एकवचने, स्यान्नाम पुंसि वा,
परन्तु गोदयोः निवासः इति खलु विग्रहः कृतः, तर्हि गोद ओस् इति द्विवचनान्तात् तत्र प्रत्ययः क्रियते। तस्य अनन्तरं जनपदे रूपित्यनेन लुप् भवति, परन्तु प्रकृतिः कस्मिन् वचने अस्ति? द्विवचने अस्ति। अतः गोदौ इति अपि तत्र द्विवचनान्ततया एव व्यवह्रियते। सम्यक्। तर्हि तत्र उच्यते, अग्रे कथयति, अत्र प्रत्ययार्थजनपदस्य तद्विशेषणस्यापि प्रकृतिवत् द्विवचनम् इति। प्रत्ययार्थजनपदस्य विशेषणं किम्? प्रत्ययार्थेन कः बोध्यते? जनपदः खलु, वा न वा? तत् जनपदार्थे अत्र कः शब्दः प्रयुक्तः अस्माभिः? गोदौ, एवं खलु? तत्र तस्य विशेषणं किम्? तत्र रमणीय इति, रमणीयशब्देन तस्य विशेषणत्वं गम्यते। अतः तस्यापि द्विवचनमेव भवति। गोदौ रमणीयौ जनपदः, एवं खलु? कुतः? विशेषणानां चाजातेः, यतः रमणीयौ इति विशेषणपदम् अस्ति इति कृत्वा। समीचीनम्। परन्तु तत्र एकः निषेधः उक्तः। तत्र किमुक्तं? जातिं वर्जयित्वा। आम्, तत्र मया पूर्वं भवतां कृते आजातेः इति विग्रहः दर्शितः खलु? तथा नास्ति, एवं किल? तत्र अजातिः इत्येव अर्थः गृहीतः भवति, नाम नै तत्पुरुषः एव आश्रितः वर्तते। एकक्षणम्। आ अव्ययं जातेः इति, नैव तथैव अस्ति। आङ् तत्र वर्जनार्थे अस्ति। आङ् इति वर्जनार्थे अपि उपयुज्यते खलु, वा न वा? तदस्माभिः समासेषु पठितं वर्तते। अतः एतादृशः सूत्रार्थः आगच्छति। मूले पश्यन्तु किम्? जातिं वर्जयित्वा इति, नाम जातित्वं यदि तत्र गम्यमानं भवति तदा न भवति। तत्र प्रत्युदाहरणं ददाति, प्रत्युदाहरणं दृष्ट्वा स्पष्टः भविष्यति विषयः। तत्र उक्तं, तत्र अजातेः किम् इति, खलु? तर्हि तत्र यद्यपि आजातेः इति प्रथमावृत्तिकारेण विग्रहः कृतः अस्ति, अहं मुख्यं विषयम् अत्र कथयामि, परन्तु वर्जनार्थः एव यदि स्वीकर्तव्यः तर्हि तत्र अजातेः इत्युक्ते सत्यपि विग्रहः शक्यः खलु कर्तुम्? कुतः? यतः प्रत्युदाहरणस्य यत्र आरम्भं कृतवान् ग्रन्थकारः, तत्र पश्यन्तु किमुक्तम्? अजातेः किम्? अजाते इति कथयति। अजाते इति वक्तव्यं वा अजातेः इति कथनीयं वा? व्याख्यात्रा यत्र आरब्धम्, अजातेः किम् इति कथनीयम्। अतः मम पुस्तके पाठः भ्रष्टः, तत्र विसर्गः योजनीयः। अजातेः किम् इति वक्तव्यम्। आम्, तत्र अस्माकं विचारः प्रचलति स्म। प्रथमावृत्तिकारेण तत्र आ इति पृथक् पदं स्वीकृत्य अव्ययाख्यं, ततः जातेः इति प्रयुक्तं वर्तते। नाम तस्य अर्थः कः? जातिं वर्जयित्वा इत्येव अर्थः तस्य, एवं खलु? तर्हि वस्तुतः अजातिः इत्येव अर्थः तत्र लभ्यते, वा न वा? अतः एव तत्र विग्रहवेलायाम् अजातेः इति उक्तवान्। नाम आङ्ः कल्पनया अपि, नाम च आ जातेः इत्येवं विग्रहे सत्यपि आङ्ः वर्जनत्वात् अजातेः अयमर्थः अपि प्राप्तुं शक्यः इति।
सम्यक्। आम्, अजातेः इति कुतः न विगृहीतम्? आजातेः इत्येव कुतः तत्र विग्रहः दृश्यमानः अस्ति पुस्तकेषु अन्येषु? यतः व्याख्यात्रा तु तस्य विग्रहः नोक्तः, न च तत्त्वबोधिन्याम् अहं पश्यामि। अतः तत्र नया एव विग्रहः कुतः न उक्तः? आङ्गा कुतः विग्रहः उच्यमानः अस्ति वर्जनार्थं स्वीकृत्य इति चेत् तत्र कः विशेषः स्यात् तत्तु चिन्तनीयं। सद्यः अत्र भवन्तः जातिं वर्जयित्वा इति एव अर्थः वर्तते, उभयथापि नयं स्वीकृत्य वा अथवा जातिं स्वीकृत्य वा इति बुद्धौ संस्थाप्य सूत्रार्थः यः कृतः जातिं वर्जयित्वा तम् आदाय एव चिन्तनं कुर्मः। तर्हि अर्थः कः आयाति नाम जातौ एषा व्यवस्था न का व्यवस्था? विशेषणानां जातेः इति या व्यवस्था उच्यते। नाम प्रकृतिवदेव तत्र विशेषणानामपि लिङ्गं वचनं च स्यात् इति व्यवस्था जातौ न भवति इति तत्र उदाहरणेन इतोपि विषयः स्पष्टतां यास्यति। एवं खलु? तर्हि तत्र कथयति पञ्चालाः जनपद इति। मूले पश्यन्तु, पञ्चालाः जनपदः कथयति जनपदशब्दस्य जातिवाचित्वात् न प्रकृतिवद् बहुवचनम् इति। जनपदशब्दः जातिवाचकः वर्तते, अतः तस्य जनपदस्य प्रकृतिवद् बहुवचनं न भवति। तर्हि अत्र प्रकृतवाक्ये पञ्चालाः जनपदः नाम जनपदः एव विशेषणं सम्पद्यते कस्य? पञ्चालाः इत्यस्य, वा न वा? तर्हि पूर्वं यदि मया क्वचित् जनपदः इत्यस्य विशेषणं पञ्चालाः इत्युक्तं तत् परिष्करणीयं, चिन्ता नास्ति। एवं पौर्वापर्यं सम्यक् विज्ञाय पठित्वैव खलु परिष्कारः भवति। जनपदः इत्यस्य पञ्चालाः इति विशेषणं यदुक्तं तत् परिष्करणीयं, तत्र पञ्चालाः इति विशेष्यस्थाने स्थापनीयं, जनपदः इति विशेषणस्थाने स्थापनीयम्। अत एव प्रकृतेपि सङ्गतिः भवति खलु। जातिं वर्जयित्वा विशेषणानां प्रकृतिवत् लिङ्गवचनं न भवति इति खलु सूत्रार्थः। तर्हि पञ्चालाः इति विशेष्यपदं, जनपदः इति विशेषणपदं खलु। तर्हि एषः जनपद इति शब्दः जातित्वं भजते, जातिवाचकः वर्तते, अतः प्रकृतिवत् अस्य बहुवचनत्वं न भवति। अतः पञ्चालाः जनपदः इत्येव वक्तव्यं। पञ्चालाः इत्यत्र तु यलोपकार्यम् अस्ति विकल्पेन, तद्वयं जानीमः। एवं खलु। ततः एकम् उदाहरणमिदम् अपरम् उदाहरणं गोदौ ग्रामः इति अत्र कथयति। अत्र ग्रामशब्दस्य जातित्वान्न प्रकृतिवद्विवचनम् इति। प्रकृतेः ग्रामशब्दः अस्ति, सः शब्दः तस्य जातित्वं वर्तते, तस्य जातिवाचकत्वं वर्तते, अतः प्रकृतिवद्विवचनं न भवति। अथवा अपि च गोदौ ग्रामः इत्येव उच्यते। एवं खलु। गोदौ जनपदः वा, तत्र यदि जनपद इति स्वीकृतः तर्हि सोऽपि एकवचने एव भविष्यति। कुतः? जातिवाचकत्वं वर्तते खलु। अतः पूर्वं तु यत् प्रयुक्तं रमणीयौ, रमणीयाः, तानि विशेषणपदानि जातिवाचकानि नासन्। यथा जनपदः जातिवाचकः भवति, ग्रामः च जातिवाचकः भवति, तथा अयं भेदः वर्तते। समीचीनम्। तर्हि गतसूत्राणामपि अत्र किञ्चित् स्पष्टता जाता, अपि च अत्रत्यः अपि अर्थः अस्माभिः विचारितः। एवञ्च विशेषणानां च जातेः इति सूत्रस्थः विषयः अपि सम्पन्नः अत्र भवति। तत्र कानिचन वार्तिकानि वर्तन्ते, तानि पश्यामः। अग्रे अत्र वार्तिकं वर्तते हरीतक्यादिषु व्यक्तिः इति। तत्र हरीतकी आदिः येषां ते हरीतक्यादयः, एवं खलु। तेषु हरीतक्यादिषु व्यक्तिः इदं वार्तिकम् इति वयं स्पष्टतया पठन्तः स्मः। वार्तिकस्य अर्थः कः? तत्र व्याख्याता कथयति। किं कथयति पश्यन्तु। वार्तिकमिदं लुपि लिङ्गं प्रकृतिवद् भवति इति।
नाम हरितक्यादयः ये शब्दाः वर्तन्ते तत्र प्रत्ययस्य लुपि सति लिङ्गं यद् भवति तदेव प्रकृतिवद् भवति, न तु वचनम् इति शेषः। अतः तत्र वार्तिके व्यक्तिः इत्यस्य एव ग्रहणं कृतं। हरितक्यादिषु व्यक्तिः इत्येव उक्तं, वचनस्य ग्रहणं न कृतं। तर्हि एतेन केवलायाः व्यक्तेः एव ग्रहणात् किं ज्ञायते? यत् लिङ्गं प्रकृतिवद् भवति, वचनं तु प्रकृतिवद् न भवति। वचनम् अर्थात् संख्या तु तत्र प्रकृतिवद् न भवति इति। एवं खलु? तर्हि एतावदुक्त्वा नाम अयं वार्तिकस्य अर्थः, ततः उदाहरणानि दीयते। उदाहरणं प्रस्तूयते। किमस्ति उदाहरणं पश्यन्तु। हरितक्याः फलानि हरितक्यः इति। एवं खलु? हरितक्याः फलानि तु नपुंसकलिङ्गे सन्ति। तर्हि तेन सह सम्बन्धः अस्ति यस्य शब्दस्य, अथवा तस्य विशेष्यपदं यद् वर्तते हरितक्यः इति, तदपि नपुंसकलिङ्गे स्यात् खलु? अथवा तद् स्त्रीलिङ्गे, तर्हि फलानि इत्यपि स्त्रीलिङ्गे स्युः, परन्तु तथा न भवति। फलशब्दः तु नपुंसकलिङ्गे एव भवति। तर्हि अत्र किम्? अत्र हरितकी ङस् इत्यस्मात् प्रत्ययः उच्यते, चातुरर्थिकः प्रत्ययः। कश्चन अणप्रत्ययः उत्सर्गत्वात् चेत् अण भविष्यति। तस्य प्रत्ययस्य लुप् भवति। केन लुप् केन कर्तव्यः तद् द्रष्टव्यम्। अग्रे सूत्रमेकं पठिष्यते। किम्? अपि च अत्र अञ् प्रत्ययः भवति। केन? अनुदात्तादेरञ् इत्यनेन सूत्रेण अञ् प्रत्ययः भवति। हरितक्यादिभ्यश्च इत्यनेन सूत्रेण तत्र अञः लुगेव भवति। कथयन्नस्ति खलु, व्याख्याता कथयन्नस्ति। हरितक्यादिभ्यश्च इति विकारप्रत्ययस्य लुप्। स च विकारप्रत्ययः अत्र अञ वा कश्चन अस्ति, यः अग्रे पठिष्यते। यतः हरितकी अस्ति, तस्याः विकारभूतानि एव भवन्ति खलु फलानि। तर्हि तत्र उच्यते अत्र प्रत्ययार्थेषु फलेषु प्रकृतित्वस्त्रीलिङ्गमेव भवति। प्रकृतित्वस्त्रीलिङ्गमेव भवति, न तु एकवचनम् इति भावः। सम्यक्। प्रकृतिः अस्ति, सा का? हरितकी ङस्। तत्र लिङ्गं किं? व्यक्तिः अर्थात् लिङ्गं किं? लिङ्गं खलु, स्त्रीलिङ्गं। प्रत्ययस्य तु लुप् कृतः। केन? हरितक्यादिभ्यश्च इत्यनेन सूत्रेण। तर्हि अधुना केवलं लिङ्गम् अत्र प्रकृतिवद् भविष्यति, न तु वचनं। हरितकी इत्यस्य स्त्रीलिङ्गं वर्तते, अतः हरितक्यः इत्यत्र बहुवचने अपि स्त्रीलिङ्गमेव भवति। आम्, हरितक्याः इत्यत्र एकवचनम् अस्ति, परन्तु एकवचनातिदेशः तु अत्र न भवति। तस्य फलानि बहुवचने अस्ति, अतः तद् बहुवचनवद् बहुवचनं भवति। अतः कुतः? यतः प्रकृतवार्तिकं किम्? हरितक्यादिषु व्यक्तिः इत्यस्मिन् वार्तिके केवलस्य व्यक्तेः एव अतिदेशस्य विषये उच्यमानं वर्तते, न तु वचनस्य अतिदेशस्य विषये उच्यमानं वर्तते। तत्र बुद्धिः कर्तव्या। एवं खलु? अतः एव तत्र हरितक्याः फलानि हरितक्यः इति भवन्ति। हरितकी इति न भवति, न तु तत्र किमपि नाम तत्र फलानां लिङ्गमपि तद् न गृह्णाति, यतः प्रकृतिवदेव लिङ्गम्। समीचीनम्। अत्र विषयः मया एकः अन्यः विचारणीयः आसीत्, नाम हरितक्यादिगणे अन्ये के शब्दाः तेन विचारिताः। यद्यपि वार्तिकम् इदं, तर्हि हरितक्यादिगणे ये शब्दाः पठिताः ते शब्दाः वार्तिककारेण कथनीयाः वस्तुतः, अथवा क्वचित् अन्यत्र ग्रन्थे उक्ताः स्युः, भाष्ये वा उक्ताः स्युः, द्रष्टव्यम्। एवं खलु? अतः तदिदं सर्वम् अपि अस्माभिः वार्तिकस्य सम्यक् अर्थं दृष्ट्वा निर्णेतव्यं। तत्र च तदेव
अस्मिन् गणे के शब्दाः भवन्ति तदर्थं तु एकवारं भाष्यं द्रष्टव्यं। यथा गणपाठः सूत्राश्रितः भवति, क्वचित् वार्तिकाश्रितः अपि दृश्यते, परन्तु वार्तिकाश्रितः यः गणपाठः सः गणपाठः तु सूत्रकारेण न लिखितः भवति। यथा वार्तिकमेव सूत्रकारेण न लिख्यते, तर्हि वार्तिकगतः गणपाठः अपि सूत्रकारः न लेखितुं शक्नोति। आम्, कदाचित् प्रयोगवशात् तत्र शब्दाः निवेशनीयाः भवन्ति, तावदेव। समीचीनम्। अद्यतनपाठे तावत् एतावन्तमेव विषयं पठामः। अग्रिमं वार्तिकं पुरस्कृत्य वयम् अग्रिमे पाठे उपस्थिताः भविष्यामः। तावता अत्रैव अद्यतनपाठस्य उपसंहरणं कुर्मः। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च चातुरर्थिकप्रकरणे तद्धितेषु चातुरर्थिकप्रकरणस्यास्य षष्ठः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।